सेवन जाश्रवणकुमारु गृहप्रवेशम् ॐ अस्मद्गुरुभ्यो नमः शुक्लां वरधरं विश्वं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेश्च विघ्नोपशान्तये यस्य वज्राद्याः पारिषुद्याः परश्वदं विघ्नं निघ्नञ्च सततं विश्वचयनं दमाश्रये तदेव लग्नं शुचिलं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे तीघ्रीघं स्मरामि यत्र योगेश्वरकृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीभुजयोर्भूचद्रुवाणी तिर्मतिर्मम स्मृते सकलकल्याणाभाजनम् यत्र जायते पुरुषस्तमजं नित्यं भुजां शरणं हरिं सर्वदा सर्वकार्येषु नास्ति श्याममङ्गलम् एषां हृदिस्थो भगवान् मङ्गलायतनो हरिः लाभस्तेषां जयस्तेषां कृतस्तेषां पराभव येषामिन्दे वरस्यामो हृदयस्तो जनार्दनः आपरामपहर्ता रं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं श्रीलक्ष्मीनारायणाभ्या ना नमः श्रीसीतारामाभ्या नमः श्रीमदर्वेरुमङ्गासमेतश्रीवेङ्कटेश्वरस्वामिने नमः मत्स्यगूर्मा दशावतारेभ्यो नमः केशवाल चैतन्य मिश्र मूर्तिभ्यो नमः गंगा द्वार पारकेभ्यो नमः अनंत गण विश्व क्षेना नृत्य सूरिभ्यो नमः प्रांग क्षपराका लाज महा भागवतेभ्यो नमः इतिवेदय ओम अच्युताय नमः उष्मांड बलिनददामि ओम ध्रुवं ते राजा वरुणो ध्रुवं देवो ध्रुवंतंद्रश्चाश्रम धारयता ध्रुव मुहूर्त मुहूर्त अस्त लक्ष्मीनारायण भगवान की ब्रह्मभूर्भुवस्व श्री गोविंद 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 एवं गुण विशेषण विसिष्टायां अस्याम शुभदितौ श्री विरहानडगोड ब्रह्मानंद नायकस्य देवदेवस्य जगतपीडिननः जगतरक्षनाथ नवदीनस्य श्री भूनीला समेत श्री श्रीनिवासस्वामिनः श्री विजयलक्ष्मी देवता भक्तस्य गोत्रो भवस्य कौलिण्य गोत्रो भवस्य संवतकुमार आचार्यनामेस्य धर्मपज्ञा आंडाल नाम्ञः ना अस्य कुमारस्य श्रेवन कुमार आचार्य नाम देश क्या? धर्मबद्ध कुमारस्य सुप्रज्ञ नाम अस्य अस्तिकुमार रसिया विश्वक्षेत्र नाम देश क्या? अस्तित्विये कुमार रसिया हैक्रिव नाम देश क्या? सहकुटुंब रसिया, धर्म काम मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थ आध्यात्मिक आदिदेविक आदि भौतिक तापत्र निवारणार्थ श्रीलक्ष्मी स्थल निवासीद्यर्थ भगवद्भागवत आचार्य कृपा कटाक्ष सिद्ध्यर्थ सकल वास्तुदोष परिहाराथ नूतन गृह द्वारपूजा आचार्य श्रीहस्ते द्वारदेवताभ्यो नमः ध्यायामी, ध्यानम् समर्पयामी, शोड़ शोभजाड़ पूजाम् समर्पयामी, नाज केला फलसेता, पुष्पाल बलिमज्जामी, ओम द्रवम् देरा जावरनो द्रवम् देवभ्रष्टधी, द्रवं दैन्द्रस्ताग मित्राश्चर्मधारयताम् द्रवम्, मंगलाशासन ब्रेण मदाचार्य भ्रोगमई ही, सर्वेष्टबुर्वे राचार्ये, सत्रुदायास्तु मंगलम् लक्ष्मीनारायणभगवानिति ॐ ध्रुवं ते राजा राजावर्णो ध्रुवं देवो बृहस्पतिः ध्रुवन्तैन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावहजातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमख्याम् अश्विनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीजुषदां कां सोऽस्मितां हिरण्यप्राकारामार्द्रां जुलन्तीं तृप्तां दर्पयन्तीम् पद्मेतां पद्मवर्णां तां यो भक्वये श्रियं चन्द्रां प्रभासामससाज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रभज्ये लक्ष्मी नश्यतां तामृणे आदित्यवर्णे तव सोधिजातो वनस्पतिस्तव वृक्षोऽस्थ बिल्वः तस्य फलानि तपसानि गन्तु मायान्तरायाश्च वाक्या लक्ष्मीः उपैतु मां देवसखकीर्तिश्च मलिनाशः प्रादुर्भूतोऽस्मिन् राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे श्रुतिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाणि निर्नृ मे गृहात् गन्धद्वारां दुराधर्षां नित्यपुष्टाङ्करीषिणीं ईश्वरी ईं सर्वभूतानां तामि हो श्रियं मनसः काममाकूतिं वाच सत्यम श्रीश्रयतां कर्दमेन प्रजाभूता सम्भव कर्दमा श्रियं वासे मे कुले मातरं पद्ममालिनीं पापशयन्तसिग्धानिचिक्ली तव स मे गृहे विषदेवीं मातरघुं श्रियं भासे मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यत्करिणीं यष्टिं विङ्गलां पद्ममालिनीम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं प्रभूतं गावो दास्योऽस्वान् इन्देयं पुरुषानहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय साक्षी विश्वप्रिये विष्णुमनोनुकूले तत्पादपद्मं महि सन्निधत्वा ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् अन्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावहजातवेदो लक्ष्मीमनपगामिनीं यस्यामिरण्यं विन्दे यङ्गामश्वं पुरुषानहम् अश्वपूर्वां नथमध्यामस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी, देवी जुषदां तां स्वस्मितां हिरण्यप्राकारामार्द्रां जलन्तीं तृप्तां दर्पयन्तीं पद्मे स्थितां पद्मवर्णान्तामिहोपह्वये श्रियम् मनसः काममाकूतिं वाच सत्यमशीमहि पशोनागुं रूपमह्नस्यमयि श्री श्रियतांशः कर्दमेन प्रजाभूतामयि सम्भवकर्दमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्रजन्तुस्निग्धानिचिक्लीतवस मे गृहे च देवीं मातरगुं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीम् सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यकरिणीं इष्टिं बिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मा वह जातवेदो लक्ष्मीमनपगामिनीं स्वामिरण्यं प्रभूतं गावो दास्योऽस्वान् इन्देयं पुरुषानहं पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी। विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं हि सन्निधत्वा हरि ॐ महादेव्यै च विद्महे विष्णुपद्मै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावहा ताम् आवहजातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं यङ्गामश्वं पुरुषानहम् अश्वपूर्वां रथमध्याम् अस्तिनाथप्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मादेवीजुषताम् तां सुस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तां योगह्वये श्रियं चन्द्रां प्रभासां यशसाजलन्तीं श्रियं लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं ब्रवति लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्थवृक्षोऽथ विल्वः तस्य फलानि तपसानुदन्तुमायान्तरायाश्च बाह्य अलक्ष्मीः उपैतु मां देवसखकीर्तिस्वमिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं कीर्ति ददातु मे शुक्तिपाशामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वार्निर्नुदमे गृहात् गन्धद्वारां दुराधर्शां नित्यपुष्टाङ्करीषिनी ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियं मनसः काममाकोतिं वाच सत्यमशीमही पशोनागं रूपमह्नस्य मयि श्रीश्रयतां इशः कर्दमेन प्रजाभूता मयि सम्भव कर्दमां श्रियं वासय मे कुले मातरं पद्ममालिनी आपश्रयन्तस्निग्धानि च क्लीतवस मे गृहे च देवीं मातरगुं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममा अच्युताय नम ओम अनंताय नम ओम गोविंदय नम मानो युगम सीर जात वेदो गामश्वम पुरुषं जगत अभिप्रदक्षिणा सिया मां परिपातया विश्वक्षेन भगवान की जय विश्वक्षेना ये वित्महे वेत्र धीमहि अन्ना शांत प्रचोदयात अन्याध्यान आवाहनाद शोडशोप जार पूजया

विशेष श्रृतीशेषविष्टायांशुदीसलांडपीडब्रह्मांडनायकदेवत्टुबि जगदर्शनाथ अवतीर्ण सेलात श्री श्रीनिवासस्वामीन श्री विजयलक्ष्मीदेवता पुण्य वाचन क्य भूमिर्भूम भूमि संप्रोक्ष्य भूमिर्भूम अंतरक्ष उपस्थेते दे देवि तिदेज्ञमन्नाथमन्नाध्याया दधे सूत्रवेष्टं सरक्षिणं कुम्भम् आकलशेषु मन्त्रेण धान्यरासौ प्रतिष्ठाप्या ध्यान आवाहनादिषोडशोपचारपूजां समर्प्या ॐ मनो हिं श्रीजातवेदो गामश्वं पुरुषं जगत् अभिप्रदग्नागहि श्रियामापरिपातय धूपदीपानन्तरं शुद्ध आचरणीयं समर्पयामि नैवेद्यं समर्पयामि मोक्ष्या परिशुच्य अमृतमस्तु अमृतोपस्तरणमसि प्रणोपानज्ञानोदानसमान समर्पयामि युगीबलैश्चकर्पूरेर्नागवल्लीधरे ऋतं मुक्ताचूर्णेन संयुक्तं ताम्बूलं प्रतिपृष्यतां ताम्बूलं समर्पयामि त्रिरण्यपुरदक्षिणां समर्पयामि कर्पूरमंगलनीराजनम मंगल चक्रराजा महनीय गुणाब्ध पद्मनाभकोजापरीशा मंगल मंगलाशास्त्रेदाचार्यपुरगमे सर्वस्त पूर्वराचार्य सकृतायास्त मंगल सुदर्शनाय विमहे महाज्वालाये धीमहे तन्नश्चक्रचोदयाचयाध्यान आवहनादोड़ रक्षाबंधन कैसे जय जय विजय विजय अनंतापराजित अतिशत सहस्रने प्रज्वल प्रज्वल ज्वल ज्वल विश्वमुधुसूदन महापुरुष नारायण जनार्दन नमस्त रक्षाबंधन मुहूर्त सु मुहूर्तस्तु आचूतपत्र शुभकंक वा पिना की रक्षा विरक्षक लक्ष्मीनृसिंहस्य कटाक्षकङ्कणं करोमिदम्पत्य अभिवृद्धिकङ्कणं विदन्ते पुण्डरीकाक्ष नमस्ते विश्वभावना नमस्तेऽस्तु श्रीकेशामहापुरुषपूर्वजा सुमङ्गलीर्यं मधूरिमार्गं समेतपश्यत सौभाग्यमस्ये दत्त्वा याथास्तं विपरेतना रक्षाबन्धनमुहूर्तस्तु मुहूर्तोऽस्तु लक्ष्मीनारायणपूजां करिष्ये ॐ सुधारिणे नमः ओम कमलाय नम ओं कांतायी नम ओं क्षमाय नम ओं क्षीरोदसंभवाये नम ओं अग्रहबलायी नम ओं वृद्धाई नम ओं अलघायी नम ओं हरवलभाय नम ओं अशोकाय नम ओं अमृतायी नम ओं दीप्तायी नम ओं लोकशोक विनाशिंग नम ओं धर्मल नम ओं करुणाई नम ओं लोकमात्रे नम ओं पद्मय नम ओम पद्मस्ताय ओम पद्माक्षी नम ओं पद्मसुंदरी नम ओं पद्मोद्भवाय नम ओं पद्मी नम ओम पद्मनाभप्रियाय प्रियाय नम ओम रमायै नमः ओम पद्नमला धरायै नमः ओम देवकी नमः ओम पद्मिनी नमः ओम पद्मगंधिनि नमः ओम पुण्यगंधायै नमः ओम सुप्रसन्नायै नमः ओम प्रसादभूषिनि नमः ओम कृपयायै नमः ओम चंद्रवदनायै नमः ओम चंद्रायै नमः ओम चंद्रा सहोदरायै नमः गणेशायै नमः शिवण ओम श्री महालक्ष्मी नम ओम श्री महालक्ष्मी नम ओम श्री विजयलक्ष्मी नम ओम श्री विजयलक्ष्मी नम ओम श्री भूदेवी नम ओम श्री भूदेव श्रीनीलाई नम ओम श्री गोदादेव नम ओम श्री गोदादेव नम ओम श्री अनंताय नम ओम श्री अनंताय नम ओम श्री गरुड़ाय नम ओम श्री गरुा ओम

ಾಯ ದಿವ್ಯಾದಿವ್ರಹಾ ವಿಗ್ರಹಾಯ ನಾರಾಯಣಾ ನಮಃ ನಾರಾಯಣಾಯ निवासाय मंगलम अस्त्री तो जनकस्तुरी निवासना मासितोर से छह लादाय देवराजाय मंगलम भगवत तो गस्तुरी कथा मार्गी दबक्ष तो निवासाय संपत्तित्राय मंगलम जीवनचल तो निवासाय रित्याय ब्रह्मास्मने सुभद्रा प्राणनादाय सुधिकर्णादाय मंगलम शपल्लव तो जपाल के सप्तलोकी निर्वाह हतुर कितने

अपचाराइम सर्वान् क्षम स्वुषोत्तम स्वस्थाभ्य पालयतायेन मगेन महिमहिषा गोब्रह्मणे शुभमस्त लोका समस्ता सुखिनो साष्टांगं प्रणम्या